दशमस्कन्धः अथ षडशीतितमोऽध्यायः 86th chapter रागं मोहनं राजोवाच ब्रह्मन् वेदितुमिच्छामः स्वसारं रामकृष्णयोः यतोपयेमे विजयो याममासीत् पितामही श्रीशुक उवाच अर्जुनः तीर्थयात्राया पर्यटन् नवनीं प्रभुः गतः प्रवासम् अशृणोत् मातुलेयीं स आत्मनः दुर्योधनाय रामस्तां दास्यतीति न चापरे तल्लिप्सुः स यतिर्भूत्वा त्रिदण्डी द्वारकामगात् तत्र वै वार्षिकान् मासान् अवात्सि स्वार्थसाधकः पौरैः समाजितो भीक्ष्णम् रामेणाजानता च सः एकदा गृहमानीय आतिथ्येन निमन्त्यतम् श्रद्धया उपकृतं भैक्ष्यं बलेन भुजे किल सोपश्यत् तत्र महतीं कन्यां वीरमनोहराय प्रीत्युत्पुल्लैः क्षणस्तस्याः भावक्षुब्धं मनोदधे स्थापितं चकमे वीक्ष्य नारीणां हृदयङ्गमम् हसन्ती व्रीडिता पाङ्गे धन्यस्तहृदये क्षणा तां परं समनुध्यायन् प्रेप्सुरर्जुनः नलेभेशं भ्रमच्चित्तः कामेन अतिबलीयसा महत्यां देवयात्रायां रतस्तां दुर्गनिर्गतां जहारानुमतः पित्रोः कृष्णस्य च महारथः रतस्थोदनुराधाय शूरांश्चारुन्दतो भटान् विद्राव्यक्रोशतां स्वानां स्वभागं मृगराडिव तच्छ्रुत्वा क्षुभितो रामः पर्वणीह महार्णवः गृहीतपादकृष्णेन सुहृद्भिः चान्वशाम्यत् प्राहिणोत् पारिबर्हाणि वरवध्वोर्मुदा बलः महादनोपस्करे भरताश्वनरयोषितः श्रीशुकोवाच कृष्णस्यासीत् द्विजश्रेष्ठः श्रुतदेव इति श्रुतः कृष्णैकभक्त्या पूर्णार्थः शान्तः कविरलं पटः सौभासविदेहेषु मिथिलायां गृहाश्रमे अनेकया आगताहार्य निर्वर्तित निजप्रियः यात्रा मात्रं तु अहरहः दैवाद् उपनमत्युत नाधिकं तावता तुष्टः क्रियाश्चक्रे तोचिताः तथा तद्राष्ट्रपालोङ्ग बहुलाश्च इति श्रुतः मैथिलो निरहमान उभावपि अच्युत प्रियो तयो प्रसन्नो भगवान् दारुकेनाकृतं व्रतम् आरुह्य साकं मुनिभिः विदेहान् प्रययौ प्रभुः नारदो वामदेवो त्रिः कृष्णः रामो असितोरुणिः अहं बृहस्पतिः कन्वः मैत्रेयः च्यवनादयाः तत्र तमायान्तं पौराजानपदा नृप उपतस्तुः स अर्घ्यहस्ताग्रहैः सूर्यमिवोदितम् आनर्तधन्व कुरुजाङ्गल कङ्कमत्स्य पाञ्चाल कुन्ति मधुकिङ्कय कोसलार्णाः अन्ये च तन्मुख सरोजमुदारः स्निग्धेक्षणं नृपपपुर्दृशिभिर्नृणान्यः तेभ्यः स्ववीक्षण विनष्टमतीं तमिष्टदृभ्यः क्षेमं त्रिलोकगुरुरर्थदृशं च यच्छन् शृण्वन् दिगन्तधवलं स्वयशोऽशुभग्नो गीतं सुरैर्नृभिरगाचनकैर्विदेहान् तेच्युतं प्राप्तमाकर्ण्य पौराजानपदा नृप अभियुर्मुदितास्तस्मै गृहीतार्हणपानयः दृष्ट्वा त उत्तमश्लोकं प्रीत्युत्पुल्लाननाशयाः कैधृताञ्जलिवेणे मुगोषतपूर्वान् तदा मुनीन् स्वानुग्रहाय सम्प्राप्तं मन्मानोतं जगद्गुरुं मैथिलः श्रुतदेवस्य पादयोपेततुः प्रभोः यमन्त्रयेतां दाक्षार्हम् आदित्येन सह द्विजैः मैथिलः श्रुतदेवस्य युगपत् संहताञ्जलि भगवान् तदभिप्रेत्य द्वयो प्रियचिकीर्षया उभयोराविशद्गेहम् उभाभ्यां तदलक्षितः श्रोतुमप्यसतान् दूरान् जनकः स्वगृहागतान् आनीतेषु आसनाग्रेषु सुखासीनान् महामनाः प्रवृद्धभक्त्या उद्दर्श हृदयास्राविलेक्षणः नत्वा तदङ्घ्रीन् प्रक्षाल्य तदपोलोकपावनीः सकुटुम्बो वहन्मूर्ध्ना पूजयान् चक्रैश्वरान्
गन्धमाल्यामरा कल्पधूपदीपार्घ्य गोवृषेये वाचा मधुरया प्रीणन्नैदमाहान्नतर्पितान् पादौ अङ्कगदौ विष्णोः संस्पृशनकैर्मुदा राज उवाच भवान् हि सर्वभूतानाम् आत्मा साक्षी स्मृतिर्विभो अत नस्त्वत्पदाम्बोजं स्मरतां दर्शनं गतः स्ववचः तदृतं कर्तुम् अस्मद्दृग्गोचरो भवान् यदा दैकान्तभक्तान्मे नानन्तः श्रीरजः प्रियः को नु त्वच्चरणाम्बोजमेवं विसृजेत् पुमान् निष्किञ्चनानां शान्तानां मुनीनां यस्त्वमात्मनः योऽवतीर्य यदोर्वंशे ऋणां संसरतामिह यशोभितेन तच्छान्ति त्रैलोक्यवृजिनापहम् नमस्तुभ्यं भगवते कृष्णाय कुण्ठमेधसे नारायणाय ऋषये सुशान्तं तपईयुषे दिनानि कतिचित् भूमन् गृहान्नो निवसद्विजैः समेतः पादरजसा पुनीहीदं निमे कुलम् इत्युपमन्त्रितोराज्ञ भगवान् लोकभावनः उवाम कुर्वन् कल्याणम् मिथिला नरयोषिता सुतदेवोच्युतं प्राप्तं सुगृहाञ्जनको यदा नत्वा मुनीं सुसंहृष्टो धुन्वन्वासो ननर्तः तृणपीठभिर्शीर्षे श्वेतान् आनीतेषु उपविश्य सः स्वागतेन अभिनन्द्याग्रीन् सभार्यः अवनिजे मुदा तदम्बसा महाभाग आत्मानं सगृगान्वयम् स्नापया चक्र उद्धर्षो लब्ध सर्वमनोरथः पलार्गणो अशिवामृताम्बुभिः मृदासुरभ्या तुलसी कुशाम्बुजैः आराधयामासयतोपपन्नया सपर्पया सपर्यया सत्त्वविवर्धनान्दसा सतर्कयामास क्तो ममान्वभूत गृहान्तकूपे पतितस्य सङ्गमः यः सर्वतीर्थास्पदपादरेणुभिः कृष्णेन चास्यात्मनिकेतभूसुरेः सुपविष्टान् कृतातिथ्यान् श्रुतेव उपस्थितः सभार्यस्वजनापत्यम् उवाचाङ्ग्र्यभिमर्शनः श्रुतदेव उवाच नाद्यनो दर्शनं प्राप्तः परं परमपूरुषः यर्हीदं शक्तिभिः सृष्ट्वा प्रविष्टो ह्यात्मसत्तया यथाशयान् मनसैवात्ममायया सृष्ट्वा लोकं परं स्वाप्नो वनविश्यावभासते शृण्वतां गततां शत्वद् अर्चतां त्वाभिवन्दताम् नृणां संवदताम् अन्तर्हृदि भास्यं मलात्मना हृदि स्थोऽपि अतिदूरस्थः कर्णविक्षिप्तचेतसा आत्मशक्तिबल अग्राह्योऽपि अन्त्युपेतगुणात्मना नमोऽस्तु ते अध्यात्मविदां परात्मनेन अनात्मने स्वात्मविभक्तमृत्यवे सकारणकारणलिङ्गमीयुषे स्वमायया संवृतरुद्धदृष्टये तत्त्वं शादि स्वभृत्यान्नः किं देव करवामह्ये एतदन्तो नृणां क्लेशो यद्भवान् अक्षिगोचरः श्रीशुकोवाच तदुक्तमित्युपाकर्ण्य भगवान् प्रणतार्तिका गृहीत्वा पाणिना पाणिं प्रहसन्तम् उवाचः श्रीभगवानुवाच ब्रह्मन्ते अनुग्रहात् सम्प्राप्तान् विद्यमून् मुनीन् सञ्चरन्ति मया लोकान् पुनन्तः पादरेणुभिः देवा क्षेत्राणि तीर्थानि दर्शनस्पर्शनार्चनैः शनैः पुनन्ति कालेन तदपि अर्हत्तमेक्षया ब्राह्मणो जन्मना श्रेयान् सर्वेषां प्रीणनामिह तपसा विद्यया तुष्ट्या किमु मत्कलया आयुतः न ब्राह्मणान् मे दयितं रूपमेतत् चतुर्भुजं सर्ववेदमयो विप्रः सर्वदेवमयो ह्यहं दुष्प्रज्ञा अविदित्वैवम् अवजानन्त्यसूयवः गुरुं मा विप्रियः विप्रम् आत्मानम् अर्चादाविज्य दृष्टयः चराचरमिदं विश्वं भावाये चास्य हेतवः मद्रूपानीति चेतस्या दत्ते विप्रो मदीक्षया तस्मात् ब्रह्मर्षीनेतान् ब्रह्मन् श्रद्धया अर्चय एवं चेत् अर्चितोऽस्म्यद्धा न अन्यथा भूरिभूतिभिः
श्रीशुकोवाच स इत्थं प्रभुनादिष्टः सख कृष्णाद्विजोत्तमान आराध्य एकात्मभावेन मैथिलश्चापसत्कीर्तिम् एवं स्वभक्तयो राजन् भगवान् भक्तभक्तिमान् उषित्वादिश्य सन्मार्ग पुनर्द्वारवती मगात् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे श्रुतदेवानुग्रहं नाम षडशीतितमोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवन स्मरणं गोविंदा गोविंदा। प्रेमिकेन्द्र गुरुनाथ महाराज की जय।